लक्ष्मीनारायणहृदयम् अथ ध्यानम्। नारायणः परं ज्योतिरात्मा, नारायणः परः, नारायणः परं ब्रह्म, नारायण नमोऽस्तु ते। नारायणः परो देवो दाता, नारायणः परः, नारायणः परो दाता, नारायण नमोऽस्तु ते। नारायणः परं ध्यानं, नारायणः परः, नारायणः परो धर्मो, नारायण नमोऽस्तु ते। नारायणः परो विद्या, नारायणः परः विश्वं, नारायण साक्षात्, नारायण नमोऽस्तु ते। नारायणः द्विधिर्जातो जातो, नारायण भवः, जातो नारायणतीन्द्रो, नारायण नमोऽस्तु ते। रविर्नारायणस्तेजा, चन्द्रो नारायणं महः, वह्निर्नारायणः साक्षात्, नारायण नमोऽस्तु ते। नारायण उपासैत्य गुरुर्नारायणः परः, नारायण परो बोधो, नारायण नमोऽस्तु ते। नारायण परं मुख्यं सिद्धिर्नारायण सुखं, सेव्यो नारायण शुद्धो, नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराख्येरधिष्ठितः, प्रेर्यमाणानां त्वया प्रेरितमानसः, त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं, ज्ञानोपासनमार्गाणां भावार्थकृद्भावभूतो भव, सौख्यप्रदो भव। त्वन्मायमोहितं विश्वं त्वयैव परिकल्पितं, त्वदधिष्ठानमात्रेण सैव सर्वत्र कारिणि, त्वमेतां पुरस्कृत्य सर्वकामप्रदाश्रये, न मे त्वदन्यस्त्रातास्ति, त्वदन्यं न हि दैवतं, त्वदन्यं न हि जानामि बालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः, तावत् सिद्धिर्भवे साध्य सर्वथा सर्वदा विभो। पापिनामहमेवाग्र्यो दयनूनं त्वमग्रणि, दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वहाज्ञां न विशिष्टश्चेन्नतस्ते तव दयालुतम्, अमोया न वशिष्ठश्चेत् दोषदस्य वृतोदयः। पापसङ्गपरिश्रान्त पापात्मा पापरूपधृको, त्वदन्यः कोऽत्र पापेद त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या गुरुस्त्वमेव, त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमुदाहृतं, यः पठे शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं मादो जप्त्वा ततःपरं, सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं, यदि चेत्य विना कृतं तत्सर्वं निष्फलं प्रोक्तं, लक्ष्मीकृत्यति सर्वदा। एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं, लक्ष्मीहृदयकं चैव तथा नारायणात्मकं, जपेद्य शङ्करीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयं मादो जप्त्वा ततःपरं, लक्ष्मीहृदयकं स्तोत्रं जपे नारायणा पुनः पुनर्नारायणं जप्त्वा, पुनर्लक्ष्मीकृतं जपेत्, पुनर्नारायणं जाप्यं शङ्करीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् शङ्कलितं ततः लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं, त्वदाज्ञां
तत्तज्जापादिकं कुर्यात् एतत् सङ्कलितं शुभं सर्वान् कामान् अवाप्नोति आदिव्याधिभयं हरेत् गोपनाथ साधना तत्सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरः तस्मात् सर्वं प्रयत्नेन गोपयेत् साधयेत् सुधीः यत्र तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवातेला भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च रात्रौ च पूजये पुष्ककद्वयं सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपना साधना लोके धन्यो भवति तत्त्वयः